नमस्कारः मित्राणि, शुभसन्ध्या। OSSTET विंशति द्वाविंशतिवर्षस्य प्रथमसत्रार्थं ये खलु सिद्धतां कुर्वन्ति तेषां कृते इदं सत्रम् अत्यन्तं महत्त्वपूर्णं भवति। सत्रे अस्माभिः अद्य चर्चा करणीया भवति संस्कृतभाषायाः महत्त्वं विषये। पूर्वं वयं संस्कृतभाषामध्ये ये भाषागतविषयाः सन्ति यथा व्याकरणस्य स्त्रीप्रत्ययसम्पर्के चर्चां कृतवन्तः। द्वितीये वर्णप्रकरणम् इति अपि कश्चन भागः भवति। तस्मात् सन्दर्भादपि न्यूनातिन्यूनं प्रश्नद्वयम् आगच्छति। अतः तस्मिन् विषये अपि अस्माकं चर्चा अभवत् एव। अद्य संस्कृतभाषायाः महत्त्वम् उद्देश्यम् इत्यादि विषये अग्रे आलोचनां कुर्मः एव। अयं भागः अपि अत्यन्तं महत्त्वपूर्णः भवति, यतोहि यदि एतद् सत्रं वीडियो सम्पूर्णरूपेण भवन्तः पश्यन्ति तर्हि न्यूनातिन्यूनं भवन्तः एक अङ्कान् इतः प्राप्तुम् अर्हन्ति एव। यतोहि एतस्मात् सन्दर्भात् निश्चयेन प्रतिवर्षम् अङ्क एकम् अथवा अङ्कद्वयं पृच्छति एव। तर्हि आरम्भं कुर्मः एव। संस्कृतभाषायाः महत्त्वसम्पर्के चर्चां कुर्मः। यदि भवन्तः नूतनाः सन्ति तर्हि भवन्तः संस्कृत मीडियम् इन्स्टाग्राम् मध्ये मां फलो कर्तुम् अर्हन्ति। तत्र संस्कृतशिक्षकाणां नियुक्तिः अथवा संस्कृतनियुक्तिसम्पर्कीयसूचनाः अहं तत्र प्रेषयामि एव। पुनश्च भवन्तः अपि यत्र टेलिग्राम् मध्ये अपि न सन्ति चेत् टेलिग्राम् मध्ये अपि प्रविशन्तु। अत्र अहं प्रत्येक वीडियोस् यत्किमपि सारांशः भवति तत् PDF रूपेण अत्र प्रेषयामि एव। तर्हि आरम्भं कुर्मः एव। ततः पूर्वं पश्यन्तु, शिक्षादानपद्धतिः इति तु 30 अङ्कानाम् आगच्छति। तत्र प्रथमभागः भवति संस्कृतशिक्षणम् इति। संस्कृतशिक्षणस्य सामान्यं महत्त्वम् उद्देश्यं, माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वं, संस्कृतशिक्षायाः सुगमं कौशलं, श्रवणं भाषणं पठनं लेखनम् इत्युक्ते एतस्मात् सन्दर्भात् पञ्च अङ्काः आगच्छन्ति। द्वितीयं किं भवति, प्रथमभागद्वयम् इत्युक्ते एतस्मात् पञ्च अङ्काः आगच्छति। अतः यदि भवन्तः संस्कृतशिक्षणस्य सामान्यं महत्त्वं विषये पठन्ति अद्य, तर्हि भवन्तः न्यूनातिन्यूनम् एक अङ्कः अथवा अङ्कद्वयं तु निश्चयेन तत्र OSSTET मध्ये प्राप्स्यन्ति एव। अत्यन्तमहत्त्वपूर्णभागः भवति एव। ततः पूर्वं सामान्यरूपेण पश्यन्तु, किमद्य विषयवस्तु अस्माकं किमस्ति, संस्कृतभाषायाः महत्त्वं महत्त्वं पश्यन्तु एकवारं। संस्कृतम् एकः शब्दः अस्ति, भाषा इति अन्य एकः शब्दः अस्ति, महत्त्वम् इति अन्य तृतीयः शब्दः अस्ति। अतः महत्त्वविषये तु भवन्तः जानन्ति एव। महत्त्वम् इत्युक्ते तत्र वेल्यू भवति। आङ्ग्लभाषायां वदामः महत्त्व इति शब्दस्य अर्थं सर्वे अवगच्छन्ति एव। संस्कृतम् इति शब्दविषये किम् उल्लिखितम् अस्ति, अनन्तरं भाषाविषये किम् उल्लिखितम् अस्ति, एतद्द्वयम् एकवारं पश्यन्तु, अनन्तरम् अग्रे गच्छामः एव। भाषा इति शब्दं यदि वयं पश्यामः, भाषाशब्दः नाम किं, भास् धातुः सह निष्पन्नः भवति। भाषाशब्दः अस्माकं संस्कृतभाषया यद् भास् धातुः इति अस्ति ततः एव निष्पन्नः भवति। प्रश्नः कदाचित् भविष्यति एव, भाषाशब्दः कुतः निष्पन्नः अस्ति इत्युक्ते भास् धातुतः निष्पन्नः भवति। प्रश्नः अपि कदाचित् भवति, भाष्यते अनया इति भाषा, भाष्यते अनया इति का इत्युक्ते भाषा इति भवति। भाषा किमर्थम् आवश्यकम् अस्ति? संसारे किं भाषां विना मनुष्य जीवितुं न शक्नोति वा? भाषा किमर्थम् आवश्यकम् इत्युक्ते, अस्माकं मनुष्यपशुमध्ये यदि प्रभेदं पश्यामः तर्हि एषः एव एकः गुणः अस्ति, मनुष्य स्वस्य भाव अभिव्यक्तिनिमित्तं नाम तस्य मुख्यसाधनं भवति भाषा एव। किन्तु पशवः ये सन्ति ते भाषां वक्तुं न शक्नुवन्ति। अतः मनुष्य अनन्तरं पशुषु एव एषः एव प्रभेदः एव अस्ति। भाव अभिव्यक्तिनिमित्तं मनुष्य स्वस्य मनस्य भावं यदि अभिव्यक्तिं कर्तुम् इच्छति तर्हि सः किं करोति, भाषया व्यवहारं करोति। यदि भाषां पश्यामः चेत् नाम भाव अभिव्यक्तिनिमित्तं भाषा अपि त्रिविधं भवति। एकं भवति लिखितभाषा, यदत्र लिखितरूपेण अस्ति तदेव भवति लिखितभाषा। यत् मौखिकरूपेण भवति तद् भवति मौखिकभाषा। अन्यमेकम् अस्ति साङ्केतिकभाषा इति। यथा ये साङ्केतिकभाषा इत्युक्ते ये बधिरः सन्ति, किमपि वक्तुं न शक्नुवन्ति, तेषां कृते या भाषा प्रचलति सा भाषा भवति साङ्केतिकभाषा इति। अतः भाव अभिव्यक्तिनिमित्तं मुख्यं साधनं भवति भाषा। तत्र पुनश्च वदति, भाषा अपि त्रिविधं भवति। अन्ये बहुत्र द्विविधमपि लिखितं भवति, त्रिविधम् इति अपि न, द्विविधमपि भवति। यथा केवलं नाम लिखितभाषा मौखिकभाषा इति अपि बहुत्र भवति, किन्तु तत्र इतोपि साङ्केतिकभाषा इति अपि परवर्तिसमये आगच्छति एव। अस्तु, किञ्चित् इदानीं संस्कृतभाषाविषये पश्यन्तु। यदा भाषायाः आरम्भविषये भवति तदा प्रारम्भिकसमये आगच्छति आदिवाङ्मयः कः इत्युक्ते आदिवाङ्मयः अस्माकं वेदः भवति।
वेद अस्माकं प्रारम्भिकसमये उल्लिखितः अस्ति। संस्कृतस्य विषये चर्चां कुर्मः। अतः संस्कृतस्य आदिवाङ्मयकाव्यं भवति अथवा आदिवाङ्मयग्रन्थः भवति वेदः। वेदेषु अपि प्रथमे आगच्छति ऋग्वेदः एव। कदाचित् प्रश्नः अपि भवति, वेदानां रचनाकारः कः इति अपि प्रश्नः आगच्छति। किन्तु यद्यपि मुख्यतः वेदानां रचनाकारः न कोऽपि भवति, तत्र सम्पादकः अथवा लिखितरूपेण तस्य कर्ता भवत्येव महर्षि व्यासदेवः एव। वेदव्यास अपि तस्य अन्य नाम अस्ति, कृष्णद्वैपायन अपि अस्ति, वेदान्तदर्शनस्य रचनाकारः अपि। अस्तु, ते तु भिन्नभिन्नविषयाः सन्ति एव। अस्तु, आदिवाङ्मयः कः इत्युक्ते ऋग्वेदः इति वक्तुं शक्नुमः एव। भर्तृहरिमतानुसारम् एत्र एकं वाक्यं प्रसिद्धं भवति, अनादि निधन अनित्या क्षम्यताम् एकं क्षणम्, अनादि निधन अनित्या वाक्सृष्टा स्वयंभुवा आदौ वेदमयी दिव्या यतः सर्वा प्रवृत्तयः। अर्थात् अत्र वदति, किं वदति, भर्तृहरिमतं भवति, अनादि निधना नित्या वाक्सृष्टा स्वयंभुवा आदौ वेदमयी दिव्या। एतत् पङ्क्ति सम्पूर्णं स्मरणे स्थापयन्तु। आदौ किमस्ति, न वेदमयी अस्ति इति वदति। यतः सर्वा प्रवृत्तयः, परवर्ती समये अन्ये अपि सर्वे अन्येषामपि सृष्टिः अभवत्। वेदमपि ब्रह्मणः मुखनिसृतवाणी इत्यपि अत्र प्रसिद्धम् अस्ति। कदाचित् प्रश्नः अपि आगच्छति, भर्तृहरिविषये अपि अस्माकं सामान्यज्ञानं भवेत्। श्लोकः तत्र लिखति, एतद् वाक्यं कस्य अस्ति, तत्र भवन्तः वक्तुं शक्नुवन्ति भर्तृहरिः इति। भर्तृहरिविषये पश्यामः चेत् भर्तृहरेः एव शतकत्रयं भवति, इत्युक्ते नीतिशतकं, वैराग्यशतकं, शृङ्गारशतकं। पुनश्च संस्कृतव्याकरणक्षेत्रे अपि तस्य महत्त्वपूर्णं योगदानं भवति, यद्भवति वाक्यपदीयम् इति। अस्तु, पश्यन्तु, वेदब्रह्मया मुखनिसृतवाणी भवति। अत्रापि अस्माकं संशयः न भवेत्। परवर्ती समये पश्यन्तु, वेदाः कति वेदाः सन्ति इत्यपि कदाचित् प्रश्नः आगच्छति। तत्र वक्तुं शक्नुवन्ति चत्वारः वेदाः सन्ति इति, इत्युक्ते ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः इति। कदाचित् प्रश्नः यदि भवति चेत् वेदत्रयीषु कः न भवति अथवा वेदत्रयी इत्युक्ते के, तत्र भवन्तः वक्तुं शक्नुवन्ति वेदत्रयीषु अथर्ववेदः एव न आगच्छति। अन्यथा ऋग्वेदः, यजुर्वेदः, सामवेदः इति क्षम्यतां त्रयः वेदाः सन्ति। चत्वारवेदः इत्युक्ते अथर्ववेदः आगच्छति। नैकेषु स्थानेषु महाभारतं पञ्चमवेदः इति लिखितं भवति। भरतस्य नाट्यशास्त्रमपि पञ्चमवेदरूपेण अपि उल्लिखितम् अस्ति। अस्तु, अग्रे पश्यन्तु। भवन्तः ज्ञातवन्तः एव, ऋग्वेदः भवति आदिवाङ्मयः इत्युक्ते प्रथमग्रन्थः, यजुर्वेदः भवति प्रथमगद्यात्मकः, सामवेदः अस्ति गायनयुक्तः इति। ऋग्वेदे केवलं मन्त्राः सन्ति, तत् सामान्यज्ञानम् आवश्यकं भवति। कदाचित् परीक्षायामपि प्रश्नः भवितुम् अर्हति एव एतस्मात् सन्दर्भात्। परवर्ती समये पश्यन्तु, परवर्ती समये उल्लिखितः अस्ति आदिपुरुषः कः। प्रश्नः पृच्छति बहुवारं, आदिपुरुषः कः इति। यतोहि तत्र सम्यक् विकल्पः किं भवति, न ब्रह्मा इति भवति। ब्रह्मा एव आदिपुरुषः अस्ति इति कुत्र उल्लिख्यते अस्ति इत्युक्ते छान्दोग्य उपनिषदे एव उल्लिखितः भवति। ब्रह्मा अस्माकम् आदिपुरुषः इति, प्रथमपुरुषः ब्रह्मा भवति एव। अनन्तरं ब्रह्मायाः मुखनिसृतवाणी भवति एव वेदः एव। तदपि प्रारम्भिकसमये कः वेदः इत्युक्ते ऋग्वेदः भवति एव। वेदत्रयिक् इत्युक्ते के, न ऋक्सां यजुर्वेदः। अस्तु, आदिपुरुषः कः इत्युक्ते ब्रह्मा भवति। परवर्ती समये पश्यन्तु, पुरुषस्य वाचिकरसः, अत्र एकं वाक्यं किं वदति, पुरुषस्य वाचिकरसः ऋग्वेदः। पुरुष आदिपुरुष इति कः भवति, आदिपुरुषः भवति ब्रह्मा एव। ब्रह्मायाः वाचिकरसः इत्युक्ते ब्रह्मस्य मुखनिसृतवाणी किम् अस्ति, न ऋग्वेदः इति वदति प्रारम्भिकसमये। तत्रापि एकं वाक्यं प्रसिद्धं भवति, पुरुषस्य वाक्रसः इत्युक्ते पुरुषाणां मुखात् यः वाणी आगच्छति अथवा या वाणी आगच्छति स एव रसः, इत्युक्ते पुरुषस्य वाचिकरसः भवति ऋग्वेदः। वाक् ऋग्रसः इत्यपि वाक्यं प्रसिद्धं भवति। वेदः एतादृश एकः ग्रन्थः भवति, यस्य अनुवादमपि आङ्ग्लभाषया अथवा भिन्नभिन्नसमये अपि अभवत् एव। यथा माक्स् मुलर् महोदयः वेदस्य कालनिर्धारणं करोति, किं न ख्रीष्टपूर्व 400 परम् इति। तस्य माक्स् मुलर् महोदयस्य चिन्तनं भवति, वेदस्य रचनाकालः किम् अस्ति इत्युक्ते 400 ख्रीष्टपूर्व 400 पूर्वम् इति। रामायणस्य विषये चर्चां कुर्मः चेत् रामायणं 200 अस्ति, ख्रीष्टपूर्व 200। इदानीम् इतः एव गणनां कुर्मः चेत् 400 पूर्वे। तद्वदेव वेदस्य कालरचना यदि कुर्मः, अद्य आरभ्य
मन्ये प्रायः 6,000 पूर्वं वेदस्य रचना भवति इति। अग्रे पश्यन्तु, संस्कृतभाषया प्राचीनरूपः भवति छन्दः इति। एतदपि स्मरणे स्थापयन्तु, संस्कृतभाषया प्राचीनरूपं कः इत्युक्ते छन्दः। संस्कृतभाषया लौकिकरूपं किम् अस्ति इत्युक्ते लौकिकरूपस्य आरम्भः कः करोति? पाणिनिः। पाणिनेः पूर्वं संस्कृतं वैदिकरूपेण आसीत्, वेदेषु एव व्यवहारः भवति स्म, जनेषु अपि तथा व्यवहारः न आसीत्। यदा पाणिनेः नाम पाणिनेः अष्टाध्यायीग्रन्थस्य रचनां करोति, ततः परमेव लौकिके इत्युक्ते लोकेषु अपि संस्कृतभाषा व्यवहारः अभवत् एव। परवर्ती अग्रे पश्यामः, अनेकाः वदन्ति यद् किञ्चित् मातृभाषया अपि वदन्तु इति, किन्तु लक्ष्यम् एतदेव अस्ति, मातृभाषा इति न, संस्कृतं संस्कृतेन पठामः इति। यत्किमपि अस्ति संस्कृतेन पठामः। नित्यं यदि भवन्तः पश्यन्ति चेत् भवतां कृते अपि अत्यन्तं सरलः भविष्यति एव। पश्यन्तु, भारते 82,700 भाषाः सन्ति एव। भाषया जनाः वार्तालापं कुर्वन्ति। एतद् सर्वकारीय रिपोर्ट् अस्ति, कदातन इत्युक्ते 2011, क्षम्यतां, 2011 नास्ति, 2001 इति भवति। 2000, हा, सम्यक् सम्यक् अस्ति, 2011 मध्ये अभवत्। जनगणनानुसारं भारते 82,700 भाषाः सन्ति। तेषु अणभारतीयानां संख्या इति पश्यामः चेत् अणभारतीयानां संख्या भवति 63 इति। अवगच्छन्ति किल? अत्र 30, क्षम्यताम्, अहं 63 इति उक्तवान्। अत्र किं भवति? 37 भवति एव अणभारतीयभाषा इत्युक्ते 36 अणभारतीयभाषा इत्युक्ते बहिस्थभाषाः। यथा पश्यन्तु, तत्र किं भवति? मराठी, जर्मनी, अमेरिकन् इङ्ग्लिश्, चैनीस् भाषा, एवं प्रकारेण विविधाः भाषाः सन्ति। याः भाषाः किं भवन्ति? भारते एव न सन्ति, अणभारतीयभाषाः। तेषु अपि पश्यामः चेत् 15 एतादृशाः भाषाः सन्ति, यासां लिपि अपि इदानीम् उपलभ्यते। पुनश्च 15 भाषाः सन्ति, यया भाषया जनाः इदानीं किं कुर्वन्ति? लेखनकार्यम् अपि कुर्वन्ति। यथा ओडिया एका भाषा अस्ति, किन्तु उत्कलप्रदेशे पश्यामः चेत् बह्व्यः भाषाः सन्ति। ओडिया इति एका मुख्य अस्माकं किम् अस्ति? भाषा अस्ति। पुनश्च ओडिया भाषाद्वारा वयं लिखामः, किन्तु ओडिशा मध्ये किम् अस्ति? कुई इति एका भाषा भवति आदिवासीजनानां कृते। तदेव सम्बल्पुरमध्ये सम्बल्पुरी इति अपि एका भाषा भवति, यत् पश्चिम उत्कले सम्पूर्णं चलति। तत्रापि भिन्नभिन्नभाषाः सन्ति एव। कटके इति भाषा अस्ति, कटके किञ्चित् भिन्नं भवति, ब्रह्मपुरे किञ्चित् भिन्नं भवति। अतः तादृशानां भाषाणां संख्या यदि पश्यामः चेत् 82,700, किन्तु सम्पूर्ण उत्कले पश्यामः चेत् केवलम् एका एव भाषा प्रचलति, या भाषा वयं लिखामः सा भवति ओडिया भाषा। तद्वदेव भारते 15 भाषाणां तु संख्या अधिका अस्ति, किन्तु लेखनकार्यं 15 भाषाद्वारा प्रचलति एव। भाषासम्पर्के इतोपि किञ्चित् अस्ति, पश्यामः एव। एतत्तु ज्ञातवन्तः, भाषाशब्दः संस्कृतभाषा भाषधातुतो निष्पन्नः भवति। भाव अभिव्यक्तिनिमित्तं मुख्यसाधनम् अस्माकं भाषा भवति। अग्रे वदति, भाषा उत्पन्न कथं भवति इत्युक्ते जनानां मुख, तालु आदिभ्यः उच्चारण अवयवेभ्यः समुच्चारितानां सार्थक ध्वनिसमुदायानां समष्टि एव भाषा अस्ति। यथा एकः शब्दः भवति, भाषाविषये उक्तवान् किल पूर्वमेव, त्रिविधं भवति। नाम एकं भवति लिखितं, मौखिकं, साङ्केतिकं। लिखितभाषामध्ये यद् लिखनयुक्तं भवति तदेव भवति लिखितभाषा। मौखिकमध्ये यत् केवलं भवन्तः शृण्वन्ति तदेव भवति मौखिकभाषा। किन्तु अग्रे किं वदति? लिखित नाम उत्पन्न कथं भवति मौखिकभाषा? न अस्माकं मुखे यद्यत् खलु उच्चारणस्थानानि सन्ति, तत्र अस्माकं मुखं किं गत्वा, जिह्वा किं करोति? स्वर्श गत्वा स्पर्शं करोति, अनन्तरमेव भाषा सृष्टिः भवति। अवगच्छन्ति किल? एतदेव सामान्यरूपेण वदति एव। जनानां मुख, तालु आदि स्थानेभ्यः, उच्चारणस्थानेभ्यः समुच्चारितानां सार्थक, सम्यक् रूपेण उच्चारितानां सार्थक ध्वनिसमुदायानां समष्टि एव का भवति? भाषा भवति एव। वर्ण प्रकरण इत्युक्ते अत्यन्तं महत्त्वपूर्ण अङ्गः भवति एव। वर्णप्रकरणात् अङ्कद्वयम् अथवा एकः अङ्कः आगच्छति। अतः वर्णप्रकरणसम्पर्के अहं स्वतन्त्रं वीडियो कृत्वा तत्र स्थापितवान् यूट्यूब् मध्ये, भवन्तः द्रष्टुम् अर्हन्ति प्लेलिस्ट् मध्ये। अन्यथा तस्य PDF तु टेलिग्राम् मध्ये अस्ति, अवश्यं पठन्तु तद् दृष्ट्वा। भाषाद्वारा व्यक्तित्वस्य विकासं भवति, समाजे स्वतन्त्रपरिचयं प्राप्नोति, सामाजिकसंस्कृतेः अपि परिचयं ददाति। पश्यन्तु, अत्र किं वदति? भाषाद्वारा किं भवति? एकस्य व्यक्तित्वस्य विकासः भवति। एकः जनः अस्ति, तस्य स्वतन्त्रपरिचयः समाजे कथं सः प्राप्स्यति इत्युक्ते भाषाद्वारा। तस्य भाषाशैली यदि उत्तमा अस्ति, तैः किं भवति? सः समाजे स्वस्य प्रतिष्ठाम् उपस्थापयति, समाजे अपि स्वतन्त्रपरिचयमपि सः प्राप्नोति।
सामाजिकसंस्कृते परिचयमपि स ददाति एव। भाषासम्पर्के भिन्नभिन्नं जनानामपि किं भवति परिभाषा अस्ति तदपि अस्माकं ज्ञातव्यं। स्वीट् महोदय वदति ध्वन्यात्मकशब्दैः विचाराणां प्रकटीकरणम् एव भाषा ध्वनिरूपेण शब्दद्वारा शब्द इत्युक्ते शब्दद्वारा ध्वनियुक्तशब्दद्वारा विचाराणां प्रकटीकरणं विचारम् इत्युक्ते विचारस्य विचाराणाम् इत्युक्ते विचारस्य चिन्तनस्य प्रकटीकरणम् इत्युक्ते प्रकाशनम् एव किं भवति भाषा भवति। ध्वनिरूपेण ये शब्दाः सन्ति तैः यदि वयम् अस्माकं विचारस्य यदि प्रकटनं कुर्मः तर्हि सा का भवति भाषा भवति। प्लाटो महोदयस्य विषये किम् उल्लिखितम् अस्ति पश्यन्तु। चिन्ता आत्मनः नीरववार्तालापः। वयं मनसि किमपि चिन्तयामः तद् किं भवति आत्मनः नीरववार्तालापः। यदा कदाचित् एकाकी भवामः चेत् किं कुर्मः कस्मिंश्चित् विषये चिन्तयामः ओसिस्टिडि परीक्षा भविष्यति तत्र कीदृशः प्रश्नाः आगमिष्यन्ति आगच्छति चेत् तत्र मम अग्रतः कः भविष्यति पृष्ठतः कः भविष्यति इत्यादि विषये उपविश्य वयं किं कुर्मः तत् चिन्तनं कुर्मः तदेव किम् उच्यते आत्मनः नीरववार्तालापः। यदि किमपि कापि समस्या भवति अथवा बहु चिन्तनं कुर्मः खलु तत् किम् उच्यते नीरववार्तालापः। किन्तु यदा तदेव मुखे आगच्छति तदा सा किम् उच्यते भाषा इति उच्यते। मुखे भवति चेत् अथवा मनसि भवति चेत् चिन्तनं केवलं मनसि भवति चेत् तत् किम् उच्यते न नीरववार्तालापः। किन्तु यदा बहिः आगच्छति मुखमाध्यमेन तदा सा किम् उच्यते भाषा इति उच्यते। परवर्ती समये किम् अस्ति दण्डी महोदयस्य वाक्यं किमस्ति वाचामेव प्रसादेन लोकयात्रा प्रवर्तते। वाचाम् इत्युक्ते वाणीप्रसादद्वारा लोकयात्रा प्रवर्तते। यदि अस्माकं वाणी सम्यक् अस्ति तर्हि अस्माकं संसारे बहु लाभः भवति एव तेन अस्माकं बहु प्रतिष्ठा प्राप्नुमः वयम्। अतः वाचामेव वाणीद्वारा एव सम्पूर्णसंसारे अपि वयं किं कर्तुं शक्नुमः स्वस्य प्रतिष्ठां स्थापयितुं शक्नुमः एव। दण्डी इति वाक्यम् आगच्छति यदा दण्डी तु संस्कृतसाहित्यस्य कश्चन महत्त्वपूर्णः अङ्गः भवति। अतः दण्डिनः कृतित्रयं दशकुमारचरितं पुनश्च तद्वदेव नाम पुनरेकवारं वदामि काव्यादर्शः दशकुमारचरितम् अवन्तिसुन्दरीकथा एवं प्रकारेण तस्य कृतित्रयं संसारे प्रसिद्धिं प्राप्नोति एव। परवर्ती अस्ति अग्रे पश्यन्तु संस्कृतभाषाविषये किम् उल्लिखितम् अस्ति। संस्कृतं भारतस्य जगतः भाषासु एकतमा प्राचीनतमा भाषा नास्ति अत्र संशयः अस्माकं। नाम अग्रे चर्चां कुर्मः भारतीयभाषापरिवारसम्पर्के। भाषा सा अपि कश्चन अत्यन्तं महत्त्वपूर्ण अङ्गः अस्ति भाषापरिवाराणां सम्पर्के। यदि पश्यामः चेत् संस्कृतभारत अथवा संसारस्य समग्रसंसारस्य प्राचीनभाषासु एकतमा भाषा अस्ति। संस्कृतभाषा अपि अन्य भिन्नभिन्न नाम भवति भारती शूरभारती अमरभारती अमरभाणी सूरवाणी ग्रीवावाणी गिर्वाणवाणी गिर्वाणी देववाणी देवभाषा संस्कृतवाक् दैवीवाक् इत्यादिभिः नामभिः एषा भाषा प्रसिद्धा। संस्कृतभाषा संसारे कथं प्रसिद्धिं प्राप्नोति इत्युक्ते तत्र भिन्नभिन्न नाम सन्ति एव। यथा नामाभिः एव संसारे प्रतिष्ठां प्राप्नोति। यथा अस्माकं संस्कृतस्य प्रसार एकसङ्घटनम् अस्ति वैश्विकसङ्घटनं तद्भवति एव संस्कृतभारती इति। भारती इत्युक्ते तत्र संस्कृतभाषामेव बोधयति न तु अन्यं किमपि। एतद् ज्ञातव्यमेव। संस्कृतभारती इत्युक्ते संस्कृतभाषायाः विकासार्थं प्रसारार्थं या संस्था कार्यं करोति सा संस्था एव भवति संस्कृतभारती। भारती इति शब्दस्य तत्र किमर्थं भवति भाषा इति। परवर्ती समये किं वदति दण्डिनः पुनश्च अन्येक उक्तिः अपि अस्ति संस्कृतं नाम दैवीवाक् अन्वख्याता महर्षिभिः इति कवि दण्डिनः बहु प्रसिद्ध उक्तिरस्ति। दण्डिनः प्रसिद्ध उक्तिः किम् अस्ति संस्कृतं नाम दैवीवाक् अन्वख्याता महर्षिभिः इति वाक्यमपि प्रसिद्धवाक्यमपि महर्षि दण्डिनः अपि भवति एव। दण्डिनां विषये तु उक्तवान् मया। अग्रे पुनश्च पश्यामः एव अग्रे किं वदति संस्कृतभाषायाः महत्त्वं विषये इतोपि किञ्चित् चर्चां कुर्मः। संस्कृतभाषा भारतीयभाषाणां जननी अस्ति अत्र संशयः न भवेत् एव कस्यचित्। अग्रे अस्ति वेदाः पुराणानि धर्मशास्त्रादि ग्रन्थानि अपि संस्कृतभाषया रचितानि सन्ति। 4 वेदाः भवन्तु 18 पुराणानि भवन्तु धर्मशास्त्राणि भवन्तु उपनिषद्ग्रन्थाः भवन्तु अथवा यत्किमपि अस्माकं शास्त्राणि भवन्तु तानि सर्वाणि अपि संस्कृतभाषया एव रचितानि सन्ति। अत्र अस्माकं संशयः न भवेत् एव। संस्कृतसाहित्यं व्याकरणम् इत्यादि सुसमृद्धम् अस्ति। अतः गुप्तयुगम् अस्माकं भारतस्य सुवर्णयुगः आसीत्। यतोहि तस्मिन् समये सर्वे भारतीयाः संस्कृतेन कथयन्तः आसन् एव। संस्कृतसाहित्यस्य रचनां पश्यन्तु। संस्कृतसाहित्ये मेघदूतं पश्यन्तु चाणक्यनीतिं पश्यन्तु शृङ्गारशतकं पश्यन्तु 64 कलाः सन्ति तद् पश्यन्तु। अतः संस्कृतसाहित्यं यथा प्रसिद्धं तद्वदेव व्याकरणं
पाणिनीयव्याकरणं नाम सङ्गणकाय उत्तमम् इति जनानां मतम् अस्ति। इदानीं व्याकरणं तु सर्वत्र अस्ति एव। व्याकरणम् आदि अपि सुसमृद्धं भवति। अग्रे किं वदति, बौद्धिक आध्यात्मिक ज्ञानादि निहितम् अस्ति अत्र। संस्कृतं पश्यामः चेत् अत्र बौद्धिकज्ञानं निहितम् अस्ति। पुनश्च किं वदति, बौद्धिकज्ञानम् आध्यात्मिकज्ञानम् इत्यादि किम् अत्र अस्ति, निहितं भवति। धर्म अत्र काम मोक्ष चतुर्विधपुरुषार्थं यथा पश्यन्तु, संस्कृतपठनस्य लक्ष्यं किम् अस्ति, धर्म अर्थ काम मोक्ष। एतत् चतुर्विधपुरुषार्थम् अपि संस्कृतम् आवश्यकं भवति। पूर्वम् इदानीं तु वयं संस्कृतं पठामः, अग्रे भवन्ति इदानीं किमर्थं संस्कृतं पठन्ति, अनेकः अपि दूरवाणीं कृत्वा पृच्छन्ति, अहं फस्ट् इयर् मध्ये अस्मि, अहं परीक्षायां लिखामि वा OSST मध्ये। कारणं तेषां किम् अस्ति, OSST पठिष्यामि इति न, धर्म अर्थ काम मोक्ष पुरुषार्थ चतुष्टयं पूर्वे आसीत्, इदानीं किं लक्ष्यमस्ति, उद्योगं प्राप्नोमि कथम् अहम्। अतः किं वदति, धर्म अर्थ काम मोक्ष पूर्वं पुरुषार्थ चतुष्टयमेव अस्माकं लक्ष्यम् आसीत्, किन्तु इदानीं केवलं धनोपार्जनं भवति एव। परवर्ती समये वदति, संस्कृतं संस्कृते एव भारतीयसंस्कृतिः निहितम् अस्ति। अस्माकं यत्र कुत्रापि भवन्तः गच्छन्तु, तत्रत्य संस्कृतिं यदि भवन्तः ज्ञातुम् इच्छन्ति तर्हि कस्य आवश्यकम् अस्ति, संस्कृतभाषया आवश्यकं भवति। विगतदिने एव तत्र दक्षिण नाम भारतस्य कर्नाटकस्य एकं अथवा केरलप्रदेशस्य, क्षम्यतां सम्यक् रूपेण ज्ञानं न भवति, तत्र ते संस्कृतविषयं पठनरताः आसन्। तस्मिन् समये संस्कृतस्य महत्त्वविषये अपि तत्र उल्लिखितः अस्ति। अतः भारतीयसंस्कृतिः कुत्र निहितमस्ति, संस्कृतभाषायाम् एव निहितम् अस्ति। अधिकं न चर्चां करोमि, यतोहि भवन्तः तु जानन्ति एव संस्कृतभाषायाः महत्त्वम् इत्यादि विषये। चरित्रनिर्माणाय अपि संस्कृतस्य नाम महत्त्वपूर्ण उपदेशवाक्यानि सन्ति, यथा मातृवत् परदारेषु, लोष्ठवत् परद्रव्येषु, आत्मवत् सर्वभूतेषु यपश्यति स पंडितः। अर्थात एतद् वाक्यम् अस्माकं नीतिशतके उल्लिखितम् अस्ति। भर्तृहरि वदति, उत्तमचरित्रनिर्माणाय यः जनः मातृवत् अन्यस्य पत्नीं पश्यति, अन्यद्रव्यं लोष्ठवत् पश्यति, यः अन्यानपि स्वपरिवारः इति चिन्तयति, सः जनः उत्तमः जनः इति। संस्कृतभाषा वैज्ञानिकभाषा इति अस्ति। एतत् श्लोकं सम्पूर्णं स्मरणे स्थापयन्तु। मातृवत् परदारेषु, परद्रव्येषु लोष्ठवत्, आत्मवत् सर्वभूतेषु यः पश्यति स पंडितः। कदाचित् प्रश्नः एतस्मात् सन्दर्भात् भवितुम् अर्हति। अग्रे अस्ति, संस्कृतं वैज्ञानिकभाषा भवति। एतत् रिग्ब्रिक्स् महोदयस्य एव उत्तम नाम किं मतमिदं भवति। स्वस्य किं सङ्गणकाय अपि उत्तमभाषा अस्ति इति रिग्ब्रिक्स् महोदय एव 1969 अथवा कदाचित् एव उक्तवान् एव, दिनाङ्कस्मरणे न आगच्छति सम्यक् रूपेण। मार्क्स् मुलर् महोदय संस्कृतस्य ऋग्वेदः अस्ति, ऋग्वेदं 1857 तमवर्षे एव अनुवादं करोति। ऋग्वेदस्य अनुवादं करोति। श्रीमद्भगवद्गीतायाः अपि अनुवादं करोति मार्क्स् मुलर् महोदय परवर्ती समये। भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृति तथा इति। बहिस्थः सन्ति इमे खलु भारतीयः न, बहिस्थस्य कश्चन वदति भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृति तथा। विल्सन् महोदयस्य वाक्यं भवति। एतत् सर्वं स्मरणे स्थापयतु, यतोहि एतस्मात् सन्दर्भात् प्रश्नाः तु निश्चयेन आगच्छन्ति एव। 1785 तमे वर्षे श्रीमद्भगवद्गीतायाः आङ्ग्ल अनुवादं करोति चार्ल्स् विल्किन्स् महोदय एव। नाम धर्मशास्त्रकार मनोवचनं भवति, एतद्देशप्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षरेन् पृथिव्यां सर्वमानवः। परवर्ती समय अस्ति, अन्यं वाक्यं द्वितीयम् अग्रे वदति। लण्डन् मध्ये एकः विश्वविद्यालयः अस्ति, सेण्ट् जेम्स् विद्यालयः। तत्र प्राथमिककक्षातः एव संस्कृतम् एकं निबन्धविषयरूपेण तत्र संस्कृतस्य पाठनं भवति एव। भारते तथा अनिवार्यं नास्ति, किन्तु अन्यप्रदेशेषु लण्डन् मध्ये तत्र सेण्ट् जोसेफ् इति विद्यालयः अस्ति, तत्र संस्कृतं विषयरूपेण ते पाठयन्ति एव। एतत् नाम केचन अत्र महत्त्वपूर्ण अंशाः सन्ति। इतोपि किञ्चित् पश्यन्तु, संस्कृतम् अस्माकं प्राचीनतमभाषा अस्ति, अत्र संशयः नास्ति। संस्कृतं वयं सांस्कृतिकीभाषा इति वदामः। किमर्थं वदामः इत्युक्ते अत्र प्रसिद्धानि वाक्यानि सन्ति। उदारचरितानां तु वसुधैव कुटुम्बकं। पूर्वं सुभाषितं भवति, अयं निजो परो वेति गणनां लघुचेतसाम्, उदारचरितानां तु वसुधैव कुटुम्बकं। सांस्कृतिकभाषा अस्ति।
सर्वे भवन्तु सुखिनः एतादृशानि वाक्यानि सन्ति, सर्वे सन्तु निरामयाः एतादृशानि वाक्यानि अपि तत्र संस्कृतं सांस्कृतिकभाषा इति अपि बोधयति। राष्ट्रीय एक क्षम्यतां वसुधैव कुटुम्बकम् एतादृशचिन्तनमपि संस्कृतभाषायां सन्ति एव। अग्रे वदति राष्ट्रीय एकतायाः भाषा भवति अपि संस्कृतं। यथा भवन्तः यदि एकात्मतास्तोत्रं पठन्ति तत्र उल्लिखितः अस्ति अयोध्या मथुरा माया काशी काञ्ची अवन्तिका वैशाली द्वारिका धेया पूरी तक्षशिला गया प्रयाग पाटलीपुत्रं विजयानगरं महत् इंद्रप्रस्थम सोमनाथम तथा अमृतसरप्रियम। अर्थात संपूर्णं राष्ट्रं यदि भवन्तः पश्यन्ति एकस्मिन् श्लोके तत्र उल्लिखितः अस्ति एकात्मता स्तोत्रं सर्वेषां नित्यं पठनीयं, तेन भूगोलज्ञानम् अधिकं वर्धते एव। संपूर्णं पश्यन्तु किं वदति अयोध्या मथुरा माया काशी काञ्ची अवन्तिका वैशाली द्वारिका धेया पूरी तक्षशिला गया। इत्युक्ते तक्षशिला पूरी अयोध्या मथुरा एतत् सर्वं भारतस्य प्रसिद्धानि स्थानानि सन्ति। प्रयागः पाटलिपुत्रं विजयनगर इत्यादि सर्वमपि इन्द्रप्रस्थं सोमनाथ अमृतसरः एतत् सर्वम् अस्माकं किं भवति प्रसिद्धानि नगराणि सन्ति। इत्युक्ते सम्पूर्णं राष्ट्रम् एकस्मिन् मध्ये एव स्थापयति। पूरा संस्कृतं यदि पश्यामः चेत् लोकभाषा आसीत् गुप्तयुगे, जनाः संस्कृतेन एव वदन्तः अपि आसन्। मित्राणि एतत् संस्कृतसम्पर्के केचन महत्त्वपूर्ण अंशाः आसन्। साम्प्रतिकसमये वयं प्रश्नान् आलोचनां कुर्मः। आदिवाङ्मयः कः? आदिवाङ्मयः कः? ऋग्वेदः यजुर्वेदः रामायणं महाभारतम्। एतावत् यदि भवन्तः दृष्टवन्तः, यदि सत्रं सम्यक् अस्ति तर्हि इतः भवन्तः लिङ्क् शेर् अपि कर्तुं अर्हन्ति स्वमित्रैः साकं। स्वस्य यत्र यत्र गणाः सन्ति तत्रापि वाट्सप् गणेषु अपि भवन्तः शेर् कर्तुम् अर्हन्ति। यतोहि इतः प्रश्नाः ये सन्ति तेषु प्रश्नेषु एकः निश्चयेन परीक्षायाम् आगमिष्यति, एषः मम विश्वासः अस्ति। अतः भवन्तः निश्चयेन एतत् शेर् अग्रे कुर्वन्तु एव। आदिवाङ्मयः इति पश्यामः चेत् आदिवाङ्मयः कः? ऋग्वेद यजुर्वेद रामायणं महाभारतं। ततः पूर्वम् आदिपुरुषः कः अस्ति इति कदाचित् प्रश्नः आगच्छति। आदिपुरुषः भवति ब्रह्मा। आदिपुरुषः अत्र न लेखनीयम्। आदिपुरुषः कः भवति अस्माकं ब्रह्मा। आदिवाङ्मयः कः भवति इत्युक्ते ऋग्वेदः इति। आदिपुरुषविषये पृच्छति चेत् ब्रह्मा इति लेखनीयं तत्र। परवर्ती प्रश्नः अस्ति अनादिनिधना डेस् दिव्या नित्या विद्या वाक्। अयं प्रश्नः 2021 सेकेण्ड् यदस्ति तद् एतत् सम्पूर्णम् आसीत् एव प्रश्नः। एवं प्रकारेण एव आसीत्, भिन्नं किमपि न आसीत् एव। अतः अनादिनिधना का इति प्रश्नम् अत्र करोति। अनादिनिधना का भविष्यति? नित्या दिव्या विद्या वाक्। पूर्वम् अहं श्लोकरूपेण एतत् नाम तत्र उक्तवान् आसम्, अतः भवन्तः अपि वक्तुं शक्नुवन्ति अनादिनिधना का भवति इति। अथवा एतस्मिन् विषये किम् उल्लिखितः अस्ति अत्यन्तं महत्त्वपूर्णं भवति। अत्र किं सम्यक् उत्तरं भवति? अनादिनिधना नित्या वाक्सृष्टा स्वयंभुवा स्वयंभूता आदौ वेदमयी दिव्या ततः सर्वो प्रवृत्तयः। क्षम्यतां यतः सर्वप्रवृत्तयः। एतद् वाक्यं भर्तृहरेः एव भवति। तत्र भर्तृहरिः किं वदति नाम अनादिनिधना अनादिनिधना नित्या वाक्सृष्टा स्वयंभूता। अग्रे अस्ति आदौ वेदमयी दिव्या यतः सर्वप्रवृत्तयः। अतः सम्यक् विकल्पः नित्य इति भवति। क्षणमेकं मध्ये मध्ये स्क्रीन् कार्यं न करोति, अतः समस्या एका आगच्छति एव। अग्रे परवर्ती प्रश्नं पश्यन्तु। डेस् ब्रह्मया मुखनिसृतवाणी वेदः रामायणं महाभारतं ऋग्वेदः। पश्यामः चेत् अत्र समुचित उत्तरं भवति वेदः अस्माकं भवति ब्रह्मयाः मुखनिसृतवाणी। अग्रे रामायणस्य रचनाकार आदिकवि वाल्मीकि, महाभारते वेदव्यासः, ऋग्वेदः अपि तथैव ब्रह्मयाः इति भवति एव। अतः आरम्भिकग्रन्थः भवति प्रारम्भिकग्रन्थः भवति ऋग्वेदः, अन्यथा ब्रह्मया मुखनिसृतवाणी भवति वेदः। अग्रे प्रश्नः अस्ति कति वेदाः सन्ति? 3 4 5 षट्। पश्यामः चेत् तत्र समुचितविकल्पः भवति 4 वेदाः सन्ति। ऋक् यजुः साम अथर्ववेदः। वेदत्रयीषु कः वेदः न वर्तते न भवति? क्षम्यतां ऋग्वेदः सामवेदः अथर्ववेदः यजुर्वेदः। पश्यामः चेत् अत्र समुचितविकल्पः भवति। कदाचित् प्रश्नः आगच्छति एवम् अथर्ववेदः एव किं भवति? वेदत्रयीषु न आगच्छति एव। ऋग्वेदः मन्त्रात्मकः भवति ऋग्वेदः, गद्यात्मकः भवति एव यजुर्वेदः,
गानात्मकः भवति सामवेदः। एतत् स्मरणे स्थापयन्तु। कदाचित् प्रश्नः आगच्छति मन्त्रात्मकः कः वेदः इत्युक्ते ऋग्वेदः, यजुर्वेदः भवति गद्यात्मकः, प्रारम्भिकगद्यकाव्यम् इत्युक्ते यजुर्वेदः इत्युक्ते गद्यं प्रारम्भिकसमये कुत्र दृश्यते? यजुर्वेदे। सामवेदः गानात्मकः भवति। परवर्तितः प्रश्नः अस्ति आदिपुरुषः ब्रह्म इति कुत्र उल्लिखितः अस्ति? वयं तु वदामः आदिपुरुषः ब्रह्म इति, किन्तु आदिपुरुषः ब्रह्म इति कुत्र उल्लिखितः अस्ति? छान्दोग्योपनिषदे, कठोपनिषदे, तैत्तरीयोपनिषदे, एतरीयोपनिषदे। पश्यामः चेत् आदिपुरुषः ब्रह्म इति छान्दोग्योपनिषदेव वदति एव। परवर्ती प्रश्नः पश्यन्तु संस्कृतभाषायाः प्राचीनरूपं किम् अस्ति? बहुवारम् अयं प्रश्नः पृच्छति एव। संस्कृतभाषायाः प्राचीनरूपं किम् इति? ऋग्वेदः, छन्दः, सामवेदः, अथर्ववेदः। अत्र बहुजनाः ऋग्वेदः इति लिखन्ति, किन्तु सम्यक् किम् अस्ति? छन्दः इति। संस्कृतभाषायाः प्राचीनरूपं भवति छन्दः। परवर्ती प्रश्नः अस्ति मनोवचनम् एतद्देशः प्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षरन् पृथिव्या सर्वमानवाः। श्लोकं नाम सर्वेषां मुखे अभवत् इति चिन्तयामि। एतत् स्मरणे अपि स्थापयन्तु एव। किं वदति नाम मनोवचनं भवति एतद्देशः प्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षरन् पृथिव्या सर्वमानवाः। एतद् अनेन संस्कृतं कीदृशी भाषा इति वयं जानीमः। प्राचीनभाषा, सांस्कृतिकभाषा, राष्ट्रीय एकतायाः भाषा किमपि न। अत्र वयं वक्तुं शक्नुमः एतत् किं भवति अनेन वयं संस्कृतम् एका प्राचीनतमा भाषा इति वक्तुं शक्नुमः एव। यतोहि एषा राष्ट्र एकता निमित्तम् अत्र न वदति एव, सांस्कृतिकविषये अपि नास्ति। अतः सम्यक् विकल्पः किं भवति अत्र? प्राचीनतमा भाषा इति अत्र भवति एव। परवर्ती अग्रे पश्यन्तु संस्कृतं नाम दैवीवाक् अन्वख्याता महर्षिः इति कस्य बहु प्रसिद्धः उक्तिः? आचार्य दण्डी, प्लाटो, चम्स्की, स्वीट्। अत्र पश्यामः चेत् सम्यक् विकल्पत्र भवति आचार्य दण्डिनः एव प्रसिद्धं वाक्यमस्ति संस्कृतं नाम दैवीवाक् अन्वख्याता महर्षिभिः इति। दण्डिनः कृतिविषये पुनरेकवारं स्मारयामि। तत्र दण्डिनः कृतित्रयम् अवन्तिसुन्दरीकथा, पुनश्च काव्यादर्श, तदनन्तरं भवति दशकुमारचरितम् इति। एवं प्रकारेण तस्य कृतित्रयमेव तत्र किं भवति? प्रसिद्धं भवति एव। अग्रे पश्यन्तु कः ऋग्वेदस्य अनुवादम् आङ्ग्लभाषायां कृतवान्? मार्क्स् मुलर्, विल्सम् चर्चिल्, चार्ल्स् विल्किन्स् अथवा कोऽपि न। अत्र पश्यामः चेत् सम्यक् विकल्पः अत्र किं भवति? ऋग्वेदस्य अनुवादम् आङ्ग्लभाषायां कः करोति इत्युक्ते मार्क्स् मुलर् महोदय एव ऋग्वेदस्य आङ्ग्ल अनुवादमेव करोति एव। क्षणमेकं मार्जयामः। ऋग्वेदस्य आङ्ग्ल अनुवादं मार्क्स् मुलर् महोदयद्वारा भवति। परवर्ती प्रश्नः अस्ति निम्नोक्तेषु चरित्रनिर्माणाय सहायिका भवति? विद्या ददाति विनयं, वसुधैव कुटुम्बकं, मातृवत् परदारेषु, उपरोक्त सर्वं। मतमिदं मम भवति। अत्र पश्यामः चेत् समुचितविकल्पः किं भवति? कदाचित् बहवः उपरोक्त सर्वम् इति वदति, किन्तु विकल्पान् एकवारं पश्यन्तु। चरित्रनिर्माणसमये कुत्र वदति? मातृवत् परदारेषु इति वदति। अग्रे परवर्ती प्रश्नं प्रति गच्छामः। प्राक् संस्कृतपठनस्य मुख्यं लक्ष्यं किम् आसीत्? धनोपार्जनं, मोक्षप्राप्तिः, पुरुषार्थचतुष्टयम्, उपरोक्त सर्वं। बहवः किं कुर्वन्ति? उपरोक्त सर्वम् इति आगच्छति चेत् प्रारम्भिकसमये तदेव चयनं कुर्वन्ति, किन्तु अत्र शुद्धं भवति। प्राक् अस्माकं संस्कृतपठनस्य मुख्यं लक्ष्यम् आसीत् पुरुषार्थचतुष्टयम् इति। इत्युक्ते तत्र एतत् बहुवारमपि पृच्छति एव संस्कृतपठनस्य पूर्वं किं लक्ष्यम् आसीत् इत्युक्ते पुरुषार्थचतुष्टयं, धर्म अर्थ काम मोक्ष। एतत् पुरुषार्थचतुष्टयं भवति। इत्युक्ते प्रारम्भिकसमये धर्म, अर्थ, पुनश्च काम, अग्रे अस्ति मोक्ष। एवं प्रकारेण अस्माकं किं पुरुषार्थचतुष्टयम् अस्माकं साधनमेव पूर्वम् अस्माकं लक्ष्यम् आसीत् संस्कृतपठनस्य। परवर्ती प्रश्नः अस्ति डेस् मुख्यसाधनं भाषा? भावग्रहणे, विषयग्रहणे, भाव अभिव्यक्ति किमपि न। पश्यामः चेत् अत्र सम्यक् विकल्पः भवति भाव अभिव्यक्ति, भावनम् अभिव्यक्ति कर्तुम्, अभिव्यक्ति इत्युक्ते प्रकटनं कर्तुं, प्रकाशयितुं मुख्यसाधनं भवति भाषा एव। ग्रहणनिमित्तं पश्यन्तु, ग्रहणनिमित्तं किम् अनेकाः माध्यमाः सन्ति एव, लिखितं भवति अथवा सङ्केतद्वारा अपि कश्चन वक्तुं शक्नोति। यदि अत्र किमपि न स्थाने यदि उपरोक्त सर्वं भवति उपरोक्त सर्वं भवति। यतो विषयग्रहणार्थं भाषा आवश्यकी भवति, भावग्रहणार्थमपि भाषा आवश्यकी भवति, भाव अभिव्यक्तिनिमित्तं, किन्तु अत्र भाव अभिव्यक्ति इति शुद्धं भवति एव। सर्वासां भारतीयभाषाणां जननी का? ओडिया भाषा, हिंदी भाषा, संस्कृत भाषा, न किमपि। अत्र उत्तरं न वदामि। अग्रे परवर्ती प्रश्नं प्रति गच्छामि। व्यक्तित्वविकासाय भाषा सहायिका भवति? भवान् भवती कियत् समर्थनं करोति? पूर्णसहमतं, सामान्यतः, असहमतः, वक्तुं न शक्नोमि। पश्यामः चेत् अत्र शुद्धं विकल्पं किं भवति?
व्यक्तित्वस्य विकासार्थं भाषा सम्पूर्णं सहायिका अस्ति इति मम मतं पूर्णम् अनेन मतेन सह पूर्णं सम्मतमेव प्रदर्शयामि एव। परवर्ती प्रश्नः अस्ति ध्वन्यात्मकशब्दैः विचारणं प्रकटीकरणम् इति प्रकटकरणमेव भाषा इति कस्य उक्तिः अस्ति? ध्वन्यात्मकशब्दैः विचाराणां प्रकटीकरणं भाषा इति उक्तिः कस्य? आचार्यदण्डी, प्लाटो, चम्स्की, स्वीट्। समीचीनम् उत्तरं, यतोहि पूर्वम् अहम् उक्तवान्, भवन्तः वक्तुं शक्नुवन्ति एव। एतत् कस्य उक्तिः अस्ति? ध्वन्यात्मकशब्दैः विचारणम् अभिव्यक्ति कस्य उक्तिः अस्ति? पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? स्वीट् इति। अत्र सम्यक् विकल्पः किं भवति? स्वीट् महोदय, नाम पाश्चात्य एव अस्ति, तस्य मतम् एतदेव भवति, ध्वन्यात्मकशब्दैः विचारणम् अभिव्यक्ति एव भाषा भवति। कदाचित् प्लाटो सम्पर्के प्रश्नः आगच्छति। प्लाटो वदति चिन्तात्मनः एव नीरववार्तालापः भवति, किन्तु तदेव यदा मुखेषु आगच्छति तदेव भाषा भवति। दण्डी वदति किं वदति नाम वाचमेव प्रसादेन लोकयात्रा प्रवर्तते। सम्यक् विकल्पः अत्र अस्ति एव स्वीट् महोदयस्य इति। अग्रे पश्यामः परवर्ती विकल्पं। सङ्गणकाय संस्कृतम् उपयुक्तभाषा इति केन उक्तं? लॉर्ड मेकाले महोदय, रिक् ब्रिग्स्, जॉर्ज राल्टन्, कोऽपि न। अत्र सम्यक् विकल्पः भवति एव रिक् ब्रिग्स् महोदय एव 1986 अथवा 69 तमे वर्षे एव 89 अथवा 86 मन्ये प्रायः तस्मिन् समये एव रिक् ब्रिग्स् महोदय वदति संस्कृतं सङ्गणकाय उपयुक्ता भाषा इति। परवर्ती प्रश्नः अस्ति भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा इति केन उक्तम्? आचार्यदण्डी, प्लाटो, चम्स्की, विल्सन्। अत्र पश्यामः चेत् सम्यक् विकल्पः अत्र किं भवति? अत्र सम्यक् विकल्पः भवति भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा। एतद् वाक्यं भवति एव अस्माकं एच्.एम्. विल्सन् महोदय। इतोपि तस्य पूर्वे भवति एच्.एस्. विल्सन्। विल्सन् इति तस्य नाम अस्ति एव। अग्रे पश्यामः परवर्ती प्रश्नः। संस्कृतं नाम डेस् अन्वेख्याता महर्षिभिः इति आचार्यदण्डिना बहु प्रसिद्धा उक्तिः। अत्र सम्यक् वाक्यं भवति दैवीवाक्, क्षम्यतां, दैवीवाक्। संस्कृतं नाम दैवीवाक् अन्वेख्याता महर्षिभिः इति उक्तिः आचार्यदण्डिना भवति। वेदवाक्यं न, शास्त्रं न, किमपि न। अत्र सम्यक् विकल्पः किं भवति? दैवीवाक् इति। अन्तिमं प्रश्नं पश्यन्तु। कदा ऋग्वेदस्य अनुवादः आङ्ग्लभाषया माक्समुल्लारेण कृतं? 1857 तमवर्षे अथवा 1867, 1789, किमपि न। अत्र पश्यामः चेत् उपयुक्तविकल्पः भवति 1857 तमे वर्षे एव ऋग्वेदस्य आङ्ग्लभाषा अनुवादं माक्समुल्लार् द्वारा भवति। किञ्चित् दीर्घात्मकसत्रम् आसीत्, किन्तु बहु उपयुक्तं सत्रम् आसीत्, यतोहि एतस्मात् सन्दर्भात् निश्चयेन परीक्षायां प्रश्नद्वयं तु आगच्छति, अत्र संशयः न भवेत्। अतः पुनश्च अग्रिमसत्रे मिलामः, तत्र इतोपि नूतनान् अंशान् चर्चां कुर्मः। तावत्पर्यन्तं विरमामि मित्राणि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः, शुभरात्रिः।